स्वाहात्वं च हविर्दाने गव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुंधरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रदा परा यया विना जगत्सर्वं भस्मीभूतमसारगं जीवन्मृतं च विश्वं च शश्वत्सर्वं यया विना सर्वेषां च परा माता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनन्दानां शिशूनां शैशवे सजा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपदः मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत् त्वया हीनो।